നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी आगामिनी शबरिगिरि मंडल मकरज्योति तीर्थाടനം अनुबन्ध्य सन्निधान पंब निलक्कल देशेषु वृत्त्यर्थं परिशीलकान् कर्मकरान् नियोक्तुं पद्धतिः देवस्वं संस्थया आविष्क्रियते। साधारणरीत्या अकुशलकर्मकराः एव तात्कालिकरीत्या वृत्त्यर्थं प्रविश्य शबरिगिरि नियमाः अजानन्तः सन् एव वर्तन्ते। विविधराज्येभ्यः आगतानां भक्तानां सेवनानि समीचीनरीत्या कर्तुं ते अशक्ताः। क्रमसमाधानपालनविषयेपि ते अज्ञाश्च भवन्ति। अस्य परिहारार्थमेव तीर्थाटनात् पूर्वकाले एव ईदृशीं पद्धतिं देवस्वं संस्था आविष्करोति। केरल सर्वकारस्य देवस्वं संघस्य आविर्भावात् परं प्रथमा एव एषा पद्धतिः। अस्याः पद्धत्याः आसूत्रणे उच्चन्यायालयस्य अनुमतिः च लब्धः अस्ति। लैङ्गिकपीडनव्यवहारे आगस्कारिकत्वेन निगृहीतस्य आल्दैवम् इति नाम्ना कुप्रसिद्धस्य अशोक खरात् महोदयस्य अतिबृहत् धननिक्षेपाः समाजे अस्य च राष्ट्रीयवाणिज्यमेखलासु सम्बन्धाः च बहिः आगच्छन्ति। 30,100 वित्तालय खाताः 60 कोटि रूप्यकाणां निक्षेपाश्च रक्षिपुरुषाः निगृहीताः सन्ति। अस्य अनुयायिनाम् उपभोक्तॄणां सन्दर्शकानां च नाम्नि एव वित्तालय खाताः ऋणदानं भूमिविक्रयाः करनिरासनं च वर्षेभ्यः यावत् सः कृतवानिति कथ्यते। महाराष्ट्र उपमुख्यमन्त्रिणः अशोक खरात् महोदयस्य च सम्बन्धाः समाजप्रवर्तिका श्रीमती अंजलि दमानिया पत्रद्वारा बहिर्मुक्ता आसीत्। बलात्सङ्गव्यवहारे मार्च मासस्य 17 दिने एव अस्य ग्रहणम् अजायत। स्वयं कारागृहे एव वर्तते। धन्यवादः।